सैरन्ध्र्यास्तदनुचिरं स्मरातुरायाः यातो भूसुललितमुद्धवेन सार्धम् आवासं त्वदुभगमोत्सवं सदैव ध्यायन्त्या प्रतिदिनवाससज्जिकायाः उपगदे त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरा विविधमाननमाददधिं मुदा रहसितां रमयां चकृषे सुखं पृष्ठावरं पुनरसौ अवृणोत्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमद्विधिवदेद्बुध एव कामं सामीप्यम् अस्त्वनिशमित्यपि नाब्रवीत् किम्। ततो भवान् देव निशासु कासुचित् मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वततन्द्रविद्बभौ। अक्रूरमन्दिरमितोत बलोद्धवाभ्या अभ्यर्चितो बहुनुतो मुदितेन तेन येनं विसृज्य विपिनागतपाण्डवेयवृत्तं विवेदित तथा धृतराष्ट्रचेष्टां विगादाजामातुः परमसुहृदो भोज नृपतेः जरासन्धेरुन्दद्यनवधि वृषान्धे तमथुरा रदात्यैर्द्योर्लब्धैः कतिपय बलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृदाः। बद्धं बलादत बलेन बलोत्तरं त्वं भूयो बलोत्यमरसेन मुमोचितैनं निःशेषदिग्जयसमाहृतविश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवां तदानीं भग्नः स लग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यधित षोडशकृत्वयेवम्। अक्षौहिणी शिव शिवास्य जगन्त विष्णो सम्भूय सैकनवदित्रिशतं तदानीम् अष्टादशस्य समरे समुपेयिषित्वं दृष्ट्वा पुरोतयवनं यवनत्रिकोट्या त्वष्ट्रा विधाप्य पुरमाशुपयोधिमध्ये तत्रादयोगबलदः स्वजनाननैषीः। पद्भ्यां त्वं पद्ममाली चकित इव पुरात् निर्गतो धावमानो म्लेच्छेषेणानुयातो वद सुकृतविहीनेन शैलेन्यलैषीः। सुप्तेनाङ्घ्र्याहतेन द्रुतमतमुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मैः गुहान्तः सुललितवपुषा तस्तिशे भक्तिभाजे। ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं वरवितदिषुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्तेस्तुल्याञ्च भक्तिं दुतसकलमलं मोक्षमप्याशु दत्त्वा कार्यं हिंसाविशुद्ध्यै तप इचित तदा प्रातलोकप्रतीत्यै। तदनु मथुरां गत्वा हत्वा च मों यवनाहृतां मगधपतिना मार्गे सैन्यैः पुरेव निवारितः। चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि मां। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।